समेताय ईश्वरपुत्राय लंबोदरस्य वरसतिविनायक स्वामिने नमो नमः। अभिवस्त्रार्थं वस्त्रं वस्त्रार्थं पुष्पं समर्पयामि। उच्चीलदाने ऊर्ध्वमन्नदाने बुद्धिपूर्वं जलन्ति। ओम श्री महागणाधिपति देवता ओम श्री वरसतिविनायक स्वामी देवता प्रीत्यर्थे आवरणार्थं तुलाभरणं समर्पयामि। आंध्रा दृश्यां नित्यविष्टंकरेशने ईश्वरीयंकरा भूतानां तायां नित्यविष्टंकरेशने ईश्वरीयंकरा भूतानां तामेव श्री जगन्नाथसमेताय श्री वरसतिविनायक स्वामी नमः। जगन्नाथां संयुवान्तराचां स्वामिदागर पुष्पाणि कल्पानि दाचां तुलसीदल बिल्वानि देवता ब्रह्मस्वरूपा पत्रार्थं जातिका पत्रार्थं नानाविध परम पुष्पार्थं पुष्पं कल्प्यात् महागणाधिपति देवताभ्यो नमो नमः। श्री वरसतिविनायक पादोदकाय लंबोदरस्य महागणाधिपति देवताभ्यो नमो नमः। दशा देवं गौरी पुत्रनायकं प्रथमं वक्रतुण्डं च एकदन्तुकं द्वितीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्भुजं लंबोदरसमं पारसंतविनायकं एकादशं द्वादशं पुष्पेत्। ओम ग्लौं गं महागणाधिपति देवाय लंबोदरविग्रहराजाय सोमकेताय पालचंद्राय वक्रतुण्डाय महाकायाय पुष्पं प्रयते। ओम श्री पार्वती नंदाय नमः। पादं पूजयामि। गणेश जगद्वल्लभाय नमः। जन्मं पूजयामि। उमाभद्राय नमः। गुरुं पूजयामि। विकटाय नमः। पंचम पूजयामि। गुरुगजाय नमः। वनं पूजयामि। उत्तमाय नमः। प्रणं पूजयामि। नादाय नमः। नाट्यं पूजयामि। उत्तमाय नमः। उदरं पूजयामि। विनायकाय नमः। वक्त्रं पूजयामि। वसदत्याय नमः। पार्वतीं पूजयामि। यम्बाय नमः। गुरुं पूजयामि। कपिलाय नमः। दण्डं पूजयामि। दण्डप्रदाय नमः। दण्डं पूजयामि। देवताय नमः। हस्तं पूजयामि। ब्रह्मचरणाय नमः। भवनं पूजयामि। सुमुखाय नमः। मुखं पूजयामि। एकदन्ताय नमः। दन्तं पूजयामि। विघ्ननेत्राय नमः। नेत्रं पूजयामि। हृदयाय नमः। गण्डिकं पूजयामि। कपिलाय नमः। पंचम पूजयामि। शिवप्रियाय नमः। शिवसं पूजयामि। सर्वमङ्गलदायाय नमः। सर्वमङ्गलं पूजयामि नमः। वक्रं पूजयामि। आमोदगमते नमः। अमृतं ताम्रपुष्पं पूजयामि। ब्रह्मगमते नमः। कटिलिपुष्पं पूजयामि। रुद्रगमते नमः। दोष्णं पुष्पं पूजयामि। विद्यागमते नमः। देवदत्तार पुष्पं पूजयामि। श्री विघ्नेश्वराय नमः। शाम्बिका पुष्पं पूजयामि। दन्तमञ्जतिसोत्साहम् अपोह धूपं दर्शयामि। द्रवदीपाङ्कमित्रात्मने नित्यप्राण देवताभ्यो नमः। तथां लभ्यतं दशवर्धनं पार्वती प्रत्यानन्दार्थं धूपं प्रयुक्तार्थं प्रत्यक्षदीपं मेलुको शुभदायका मेलुको भूपालका मेलुको शुभदायका मेलुको भूपालका మంత్రగానము పలికెను ప్రాగ్దిశాంగన భాల
సరస చేరితి శ్రీకరా ఆది పూజను ఆచరించి అంజలితో దయాకరా వరుసదీరిన భక్తవరులతో సరస చేరితి శ్రీకరా ఆది పూజను ఆచరించి అంజలితో దయాకరా పాదముల కడ నాద సుమములు పరచినాను పరాత్పరా మంగళము శ్రీరాగ ప్రియకర మహిత రూప గణేశ్వర మేలుకో శుభదాయక మేలుకో భూపాలక మేలుకో శుభదాయక